जात वेद से सुनवा मसोम मराती यतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानावेव सिंधुं दुरितात्यग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टा दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसि नमः अग्ने त्वं पारया नव्यो अस्मान् स्वस्ति भिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातो कायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदस्यन्धुन्न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणान्योऽस्माकम् बोध्यविता तनूनां प्रतनाजितगं सहमानमुग्रमग्निगुं हुवेम परमात् सदस्थात् सनः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमेड्व अध्वरेषु सन्नाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयि जोनिषिक्तं तवेन्द्रविष्णोरनु सञ्चरीम नाकस्य पृष्टमविसंवसानो वैष्णवीं लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।